नमस्कार। संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पूर्व पाठों में हमने त प्रत्ययांतों के बारे में जानकारी प्राप्त की। इस पाठ में हम उसका पुनः स्मरण करेंगे और प्रयोग श्रृंखला में आगे बढ़ेंगे। नमस्ते श्रीमन्। शुभं भूयात्। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे भिन्न भिन्न लकारेषु वयं कर्मणि भावे च प्रयोगान् ज्ञातवन्तः। इदानीं तेषां पुनस्मरणं कुर्मः। अत्र कानिचन वाक्यानि प्रदत्तानि सन्ति। तत्र कर्मपदम् एकवचनान्तम् अस्ति। भवद्भिः बहुवचने परिवर्तनं कृत्वा वक्तव्यम्। अस्तु वा? अस्तु। एकम् उदाहरणम् अहं वदामि। बालेन पाठः अपठ्यत। बालेन पाठाः अपठ्यन्त इति भवति। इदानीं भवन्तः वदन्तु। लेखकेन लेखः अलिख्यत। लेखकेन लेखाः अलिख्यन्त। शिक्षकेन छात्रः अपाठ्यत। शिक्षकेन छात्राः अपाठ्यन्त। कृषिकेन कार्यम् अक्रियत। कृषिकेन कार्याणि अक्रियन्त। वानरेण फलम् अखाद्यत। वानरेण फलानि अखाद्यन्त। अध्यापकेन विषयः अबोध्यत। अध्यापकेन विषयाः अबोध्यन्त। व्यवस्थापकेन व्यवस्था अकल्प्यत। व्यवस्थापकेन व्यवस्थाः अकल्प्यन्त। निदेशकेन अवसरः अदीयत। निदेशकेन अवसराः अदीयन्त। गिरीशेन जलम् अपीयत। गिरीशेन जलानि अपीयन्त। मालया शाटिका अध्रियत। मालया शाटिकाः अध्रियन्त। शिशुना क्षीरम् अपीयत। शिशुना क्षीराणि अपीयन्त। ऋषिणा तपः आचर्यत। ऋषिणा तपांसि आचर्यन्त। समीचीनम्। अत्र जलानि क्षीराणि इति रूपाणि शुद्धानि एव, किन्तु प्रयोगे विरलानि। इदानीं वयम् अन्यम् एकम् अभ्यासं पश्यामः। अत्र कानिचन अपूर्णानि वाक्यानि दत्तानि। अस्मिन् पार्श्वे धातवः निर्दिष्टाः सन्ति। भवन्तः तत्प्रत्ययान्तम् उपयुज्य वाक्यानि वदन्तु। बालेन पाठः पठ्। बालेन पाठः पठितः। बालिकया पद्यं लिख्। बालिकया पद्यं लिखितम्। प्रेक्षकैः नाटकं दृश्। प्रेक्षकैः नाटकं दृष्टम्। सर्वैः भोजनं कृ। सर्वैः भोजनं कृतम्। छात्रेण लेखनी आनी। छात्रेण लेखनी आनीता। शिशुना क्षीरं पा। शिशुना क्षीरं पीतम्। भक्तैः देवः नम्। भक्तैः देवः नतः। रसिकैः गानं श्रु। रसिकैः गानं श्रुतम्। अश्वाभ्यां रथः उः। अश्वाभ्यां रथः ऊढः। गृहिण्या अन्नं पच्। गृहिण्या अन्नं पक्वम्। समीचीनम्। अभी तक आपने जो अभ्यास देखा उसमें त प्रत्ययांत रूपों का प्रयोग था। इदानीं वयं नूतनम् अंशं
ज्ञास्यामः। प्रसादेन पुस्तकं पठ्यताम्, लतया पद्यं गीयताम्, सेवकेन कार्यं क्रियताम्। अत्र पश्यन्तु, प्रसादेन पुस्तकं पठ्यताम्, लतया पद्यं गीयताम्, सेवकेन कार्यं क्रियताम्। अत्र पठ्यताम्, गीयताम्, क्रियताम् इति लोट्लकारस्य कर्मणि रूपाणि सन्ति। इदानीम् अहं लोट्लकारस्य कर्तरि रूपाणि वदामि, भवन्तः कर्मणि रूपाणि वदन्तु। गच्छतु, गम्यताम्, पिबतु, पीयताम्, लिखतु, लिख्यताम्, पश्यतु, दृश्यताम्, जानातु, ज्ञायताम्, पृच्छतु, पृच्छताम्, करोतु, क्रियताम्, खादतु, खाद्यताम्, त्यजतु। त्यज्यताम्। समीचीनम्। कविना काव्यं लिख्यताम्, वृद्धेन पत्रिका पठ्यताम्, बालेन चित्रं दृश्यताम्। एवम् एव कर्मणि प्रयोगस्य नियमान् स्मृत्वा एकैकं वाक्यं कुर्वन्ति वा? अस्तु, कुर्मः। भवती वदतु। सख्या सत्यम् उच्यताम्, गोपालेन देवः नम्यताम्, राजना जनः पाल्यताम्, श्रद्धया हस्तकन्दुकः क्रीड्यताम्, भवता पाठः पाठ्यताम्, एतया फलं खाद्यताम्, धेन्वा तृणं खाद्यताम्, मात्रा आपणः गम्यताम्, त्वया पद्यं रच्यताम्, छात्रेण क्रीडाङ्गणे क्रीड्यताम्, तेन समाजसेवा क्रियताम्। गम्यताम्, पठ्यताम्, लिखिताम् आदि कर्मणि लोट लकार के रूप हैं। कई धातुओं का लोट लकार का रूप अभी तक आपने सुना। इदानीं वयम् अन्यम् एकम् अभ्यासं पश्यामः। अत्र अपूर्णानि वाक्यानि सन्ति। अत्र धातवः सन्ति। एतेषां कर्मणि लोट्लकार रूपाणि प्रयुज्य वाक्यानि पूर्णानि कुर्वन्तु। यथा बालकेन चित्रं दृश्यताम् इति भवति। तथैव अन्यानि वाक्यानि कुर्वन्तु। छात्रेण आसन्दः नी, छात्रेण आसन्दः नीयताम्, शिष्येण दक्षिणा दा, शिष्येण दक्षिणा दीयताम्, मया समाचारः श्रु, मया समाचारः श्रूयताम्, चोरेण वस्तूनि चुर्, चोरेण वस्तूनि चोर्यन्ताम्, अध्यापिकया विषयः ज्ञा, अध्यापिकया विषयः ज्ञायताम्, बालिकया श्लोकः स्मृ, बालिकया श्लोकः स्मर्यताम्, निरीक्षकेण प्रश्नः पृच्छ, निरीक्षकेण प्रश्नः पृच्छ्यताम्, गोविन्देन माधवः प्रेष्, गोविन्देन माधवः प्रेष्यताम्, उपाध्यायेन वेदाः बुद्ध, उपाध्यायेन वेदाः बुध्यन्ताम्, मात्रा पुत्रः तर्ज, मात्रा
पुत्रः तर्ज्यताम् महोदयेन प्रबन्धाः वच महोदयेन प्रबन्धाः उच्यन्ताम् मूल धातु देख के लोट लकार का प्रयोग करके वाक्य कैसे बनना है ये भी अभी आपने देखा। इदानीं पश्यन्तु अत्र यत्र यत्र कर्मपदानाम् एकवचनान्तम् अस्ति तत्र बहुवचनान्तं कृत्वा वाक्यानि पूर्णानि कुर्वन्तु। अत्र यत्र यत्र कर्मपदानाम् एकवचनान्तं रूपम् अस्ति तत्र कर्मपदानां बहुवचनान्तं रूपं कृत्वा वाक्यानि पूर्णानि कुर्वन्तु। यथा बालकेन चित्राणि दृश्यन्ताम् तथैव अन्यानि वाक्यानि वदन्तु। छात्रेण आसन्दः नी छात्रेण आसन्दाः नीयन्ताम् शिष्येण दक्षिणा दा शिष्येण दक्षिणाः नीयन्ताम् मया समाचारः श्रु मया समाचाराः श्रूयन्ताम् चोरेण वस्तूनि चुर्। अत्र पश्यन्तु अत्र वस्तूनि इति बहुवचने एव अस्ति अतः चिन्ता नास्ति। कथं भवति? चोरेण वस्तूनि चोरयन्ताम् समीचीनम्। अध्यापिकया विषयः ज्ञा अध्यापिकया विषयाः ज्ञायन्ताम् बालिकया श्लोकः स्मृ बालिकया श्लोकाः स्मर्यन्ताम् निरीक्षकेण प्रश्नः पृच्छ निरीक्षकेण प्रश्नाः पृच्छन्ताम् गोविन्देन माधवः प्रेष्। पश्यन्तु अत्र माधवस्य स्थाने शिष्यः इति योजयन्तु। गोविन्देन शिष्याः प्रेष्यन्ताम् उपाध्यायेन वेदाः बुद्ध उपाध्यायेन वेदाः बुध्यन्ताम् मात्रा पुत्रः तर्ज मात्रा पुत्राः तर्ज्यन्ताम् महोदयेन प्रबन्धाः वच महोदयेन प्रबन्धाः उच्यन्ताम्। एवं लोट्लकारस्य कर्मणि रूपाणि भवन्तः ज्ञातवन्तः। कर्मणि लोट लकार में एक वचन से बहुवचन में परिवर्तन का अभ्यास अभी तक आपने देखा। मैं समझती हूँ कि अब तक आपको कर्मणि लोट लकार के बारे में सही जानकारी प्राप्त हो गई होगी। वयम् इदानीम् एकं सुभाषितं शृण्मः। गौरवं प्राप्यते दानात् न तु वित्तस्य सञ्चयात्। गौरवं प्राप्यते दानात् न तु वित्तस्य सञ्चयात्। स्थितिरुच्चैः पयोदानाम् स्थितिरुच्चैः पयोदानाम् पयोधीनाम् अधः स्थितिः। गौरवं प्राप्यते दानात् न तु वित्तस्य सञ्चयात्। स्थितिरुच्चैः पयोदानाम् पयोधीनाम् अधः स्थितिः। पयोधीनाम् अधः स्थितिः। गौरवं प्राप्यते दानात् न तु वित्तस्य सञ्चयात्।
स्थितिरुच्चैः पयोधीनाम् अधस्थितिः पयोधीनाम् अधस्थितिः। सुभाषितकारः वर्णयति यत् यः दाता अस्ति सः समाजे औन्नत्यं श्रेयः यशः च सम्पादयति। एषः विषयः सुभाषितकारैः एवं समर्थितः अस्ति। एवमेव यः स्वीकरोति सः अधः तिष्ठति। पश्यन्तु, मेघाः यथेष्टं जलं वर्षन्ति। एषः समुद्रः तत् सर्वं जलं स्वीकृत्य सञ्चिनोति। अतः यः दाता अस्ति सः उपरि तिष्ठति, यः स्वीकर्ता अस्ति सः अधस्तरे तिष्ठति। सुभाषित का अर्थ: धन का दान करने से गौरव बढ़ता है, ना तो संग्रह करने से। मेघ पानी का वितरण करता है, इसलिए वह ऊपर रहता है। समुद्र पानी का संचय करता है, इसीलिए वह नीचे रहता है। तात्पर्य यह है कि हमें धन का व्यर्थ रूप से संग्रह नहीं करना चाहिए, बल्कि वितरण करना चाहिए। ऐसा करने से हमारा गौरव बढ़ता है। पूर्वं राष्ट्रकूटवंशे नृपतुङ्गः नाम राजा आसीत्। सः धर्मनिष्ठः न्यायनिष्ठः भूत्वा सर्वाः प्रजाः स्वपुत्रान् इव पालयति स्म। तस्य राज्ञः एकः पुत्रः आसीत्। तस्य नाम कृष्णः इति। सः समस्त दुर्गुणसम्पन्नः, अविवेकी, शीघ्रकोपी च आसीत्। सः सर्वदा पितरं निन्दति स्म, प्रजाः पीडयति स्म। अतः तस्य पिता बहु दुःखितः जातः। एवमेव कालः अतीतः, कृष्णः प्रौढः जातः, किन्तु तस्य मनसि दुर्गुणाः एव पूरिताः अभवन्। सः शत्रुपक्षं प्रविष्टवान्, शत्रुराजस्य पुत्रीं परिणीतवान्, शत्रुभिः वशीकृतः जातः। विपर्यासं पश्यन्तु, एकस्मिन् दिने सः स्वराज्यस्य उपरि एव आक्रमणं करोति। चक्रवर्ती नृपतुङ्गः स्वयं रणरङ्गं प्रविष्टवान्, यतः सः शूरः धीरश्च आसीत्। पुत्रेण कृष्णेन साकं युद्धमपि कृतवान्। युद्धे कृष्णः पराजितः, तस्य बन्धनमपि जातम्। न्यायालये विचारणा आरब्धा। पिता नृपतुङ्गः एव न्यायाधीशः, पुत्रः कृष्णः अपराधी। निर्णयः कथं भवेत् इति सर्वासां प्रजानां कुतूहलं। कृष्णः सत्यम्, अहम् अपराधी इति स्व अपराधम् अङ्गीकरोति, पश्चात्तापं च प्रकटयति। न्यायपीठेन उद्घोषणा कृता। कृष्णः अक्षम्यम् अपराधं कृतवान्, तस्य मरणदण्डनम् एव वरम् इति। जनाः सर्वे मूकाः जाताः। एकः एव युवराजः अस्ति। यदि सः अपि मरणत्वं प्राप्नोति तर्हि अत्र अराजकता एव भवति। अतः राजपुत्रः जीवतु, राजपुत्रः जीवतु इति तेषां सर्वेषामपि इच्छा आसीत्। जनाः नृपतुङ्गं प्रार्थितवन्तः, जीवदानेन युवराजं रक्षतु इति। प्रजाजनानां सर्वेषाम् आग्रहानुसारेण राजा नृपतुङ्गः पुत्राय जीवदानेन अनुग्रहं कृतवान्। पुत्रञ्च उक्तवान्, एते जनाः एव भवते
प्राणदानं कृतवन्तः। एतेषां प्रजाजनानां सेवा भवता अवश्यं कर्तव्या। युवराजः कृष्णः तद् अङ्गीकृतवान्। तदनन्तरं तथैव जीवितवान् च। कथायाः अर्थः अवगतः खलु? अवगतः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।